तनाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। गुरवे नमः। गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। गुरवे नमः। गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। गुरवे नमः। गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः।